నారాయణీయం దశకం 83. రామేథ గోకులగతే ప్రమదా ప్రసక్తే హూతానుపేత యమునా దమనే మదాంధే స్వైరం సమారమతి సేవకవాదమూఢో దూతం న్యయుంక్త తవ పౌండ్రక వాసుదేవః నారాయణో హమవతీర్ణ ఇహాస్మి భూమౌ దత్సే కిల త్వమపి మామకాలక్షణాని उत्सृज्य तानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसित सभायां दूते तया तवति यादव सैनिकैस्त्वं यातो ददर्शि तव वपुः किल पौण्ड्रकीयं तापेन वक्षसि कृताङ्कमनल्पमूल्या श्रीकौस्तुभं मकरकुण्डलपीतचेलं कालायसं निजसुदर्शनमस्य तोस्या कालानलोत्करकिरेण सुदर्शनेन शीर्षं चकर्तितं ममर्दितश्चास्य सेनां तन्मित्रकाशिपाशिरोऽपि चकर्तकास्यां जाल्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमतिचिरं सः सायुज्यमेव भवदैक्यधिया गतोऽभूत् को नाम कस्य सुकृतं कथमित्यमेयात् काशीश्वरस्य तनयोत सुदक्षिणाख्यः सर्वं प्रपूज्य भवते विहिता विचारः कृत्यानलं कमपि बाणरणातिभीतैः भूतैः कथञ्चन वृथैः सममभ्यमुञ्चत् तालप्रमाणचरणामखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्थमासु विससज्जित कालचक्रम् अव्यापतत्यमितधाम्नि भवन् महास्त्रे हाहेति विद्रुतवती खलु घोरकृत्या रोषा सुदक्षिणमधिक्षिणचेष्टितं तं पुप्लोषचक्रमपि काशीपुरीमदाक्षीत् स खलु विविधो रक्षोघाते कृतोपकृतिः पुरा तव तु कलया मृत्युं प्राप्तुं तथा कलतां गतः नरकसचिवोद्देशक्लेशं सृजन्नगरान्तिके झटिति हलिनायुध्यन्नद्धा पाततलाहतः साम्बं कौर्यपुत्री हरणनियमितं सान्त्वनार्धीकरूणां यातस्तद्वाक्यरोषात् द्रुतकरिनगरो यो मोचयामास रामः ते घात्याः पाण्डवे यैरिति यदुपृतनां नामुचस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे नारायण अखिल गुरो भगवन् नमस्ते।